श्रीदशमहाविद्यास्तोत्रम्। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितां श्रीदुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बाला मबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्या मनित्यगणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजा मष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं वरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धि शङ्करी। चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीं। उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितां श्रीदुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बाला मबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्या मनित्यगणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजा मष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं वरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति। सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे। शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धि शङ्करी। चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं। जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं। करालां विकटां घोरां मुण्डमालाविभूषितां। हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां। हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां। मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीं। उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां। नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां। प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं। आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितां। श्रीदुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बाला मबलागणभूषितां। शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां। नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्या मनित्यगणवर्जितां। सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं। महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजा मष्टादशभुजां शुभां। त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं। कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं। षोडशीं विजयां भीमां धूम्रां च बगलामुखीं। सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं वरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धि शङ्करी। चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम्। आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितां श्रीदुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बाला मबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्या मनित्यगणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजा मष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं वरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी। चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीं। उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितां श्रीदुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बाला मबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्या मनित्यगणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां। रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजामष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं वरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धि शङ्करी। चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम्। आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितां श्रीदुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बाला मबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्या मनित्यगणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजामष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्वविद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं वरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धि शङ्करी। चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम्। उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितां श्रीदुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बाला मबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजामष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं वरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धि शङ्करी। चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितां श्रीदुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीम्। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बालामबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येयामर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजामष्टादशभुजां शुभां। त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम्। अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं। षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं। प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं वरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी। चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं। करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां। नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां। प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम्। आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितां श्रीदुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालामबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यामनित्यगणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजा मष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम्। अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं। प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं वरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी। चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमालाविभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां। नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं। आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितां श्रीदुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बालामबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं। सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्या मनित्यगणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं। महेशभक्तां माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजा मष्टादशभुजां शुभां। त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवां। अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं। कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं। षोडशीं विजयां भीमां धूम्रां च बगलामुखीं। सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं। प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं वरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी। चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी। नमस्ते चण्डिके चण्डी चण्डमुण्डविनाशिनी। नमस्ते कालिके काल महाभयविनाशिनी। शिवे रक्ष जगद्धात्री प्रसीद हरिवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं। जगत्क्षोभकरीं विद्यां जगत्सृष्टिविधायिनीं। करालां विकटां घोरां मुण्डमालाविभूषितां। हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौर वर्णालङ्कारभूषितां। हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्ध विद्याधरगणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गा दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्र तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटिकां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यानाथप्रपूजितां श्रीदुर्गां धनदामन्न पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बाला मबलागणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्व शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्या मनित्यगणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यामहेश्वरीं महेशभक्तां माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनादेवीं लोलजिह्वां सुरेश्वरीं चतुर्भुजां दशभुजा मष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नमस्तां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूम्रां च बगलामुखीं सर्वसिद्धिप्रदां सर्व विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारं मन्त्रसिद्धये। इत्येवं वरारोहे स्तोत्रं सिद्धिकरं प्रियं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिनी। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धिः स्यात् स्तोत्रपाठाद्धिशङ्करी। चतुर्दश्यां निशाभागे शनिभौमदिने तथा निशामुखे पठेत् स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि मन्त्रसिद्धिरनुत्तमा। जागर्ति सततं चण्डी स्तोत्रपाठाद्भुजङ्गिनी। इति श्रीमुण्डमालातन्त्रे एकादशपटले दशमहाविद्यास्तोत्रं सम्पूर्णम्।